नमस्कारः। न्यायसिद्धान्तमुक्तावल्याः पाठे भवतां समेषां पुनः स्वागतम्। इदानीं साधर्म्यवैधर्म्यनिरूपणप्रकरणं प्रचलति न्यायसिद्धान्तमुक्तावल्याम्। इदानीं यावत् व्याप्यवृत्तिक्षणिको विशेषगुणयिष्यते एतावत्पर्यन्तं ग्रन्थः पाठितः आसीत्। इदानीं क्रमः भवति अग्रेतनस्य ग्रन्थस्य रूपद्रवत्वप्रत्यक्षयोगिनः प्रथमास्त्रयः। इदानीं तावत् पृथिवी जलतेजसां साधर्म्यमाह। इदं तावत् पृथिवी जलतेजसां साधर्म्यं भवति त्रयाणां। तदुक्तं रूपद्रवत्वप्रत्यक्षयोगिनः। रूपवत्वं, द्रवत्ववत्वं, प्रत्यक्षयोगित्वं च। एतत्त्रयं पृथिवी जलतेजसां साधर्म्यं भवति। तथा च रूपवत्वं पृथिव्यामपि अस्ति, जलेपि अस्ति, तेजस्यपि विद्यते। पृथिव्यां सप्तविधो रसः, जले तु अभास्वरशुक्लो रसः, तेजसि तु भास्वरशुक्लो रसः। तथैव द्रवत्वमपि पृथिवी जलतेजसोः विद्यते। पृथिव्यां नैमित्तिकं द्रवत्वमस्ति, तेजस्यपि नैमित्तिकं द्रवत्वमस्ति, वायौ तु सांसिद्धिकं द्रवत्वमस्ति। परन्तु द्रवत्वत्वम् एतेषु त्रिष्वपि विद्यते। पुनश्च प्रत्यक्षयोगित्वं, प्रत्यक्षयोगित्वमपि एतेषु त्रिषु विद्यते। यतोहि पृथिव्याः अपि प्रत्यक्षं जायते, जलस्यापि प्रत्यक्षं जायते, तेजसोऽपि प्रत्यक्षं जायते। अन्येषां द्रव्याणां प्रत्यक्षं न जायते। यद्यपि वक्तुं शक्यं यत् अन्येषामपि द्रव्याणां प्रत्यक्षं जायते यथा आत्मनः। आत्मनः मानसप्रत्यक्षविषयत्वात्। तदिदानीम् अग्रे व्याख्यायां न्यायसिद्धान्तमुक्तावल्यां व्याख्यास्यते यत् अत्र प्रत्यक्षयोगित्वं नाम बाह्येन्द्रियजन्य लौकिकप्रत्यक्षविषयत्वं भवति। अतएव बाह्येन्द्रियजन्यलौकिकप्रत्यक्षविषयत्वम् आत्मनि नास्ति। आत्मनि तु अन्तरिन्द्रियजन्यलौकिकप्रत्यक्षविषयत्वं विद्यते। यतोहि आत्मनः प्रत्यक्षं मनसा जायते, न तु बाह्येन केनचिदपि इन्द्रियेण। अतएव आत्मनः प्रत्यक्षं यत् प्रोक्तमस्ति तद् आत्मनः प्रत्यक्षं बहिरिन्द्रियजन्यं न भवति। तथा च बहिरिन्द्रियजन्यलौकिकप्रत्यक्षविषयत्वम् आत्मनि न गच्छति। बहिरिन्द्रियजन्यलौकिकप्रत्यक्षविषयत्वं केवलं पृथिवी जलतेजसामेव भवति। तदेवाह अत्र रूपद्रवत्वप्रत्यक्षयोगिनः प्रथमास्त्रयः इति वाक्येन पुनश्च तस्य व्याख्यानम् आरभते ग्रन्थकारः रूपद्रवत्वेति। तदेवाह पृथिव्यप्तेजसां रूपवत्वं द्रवत्ववत्वं प्रत्यक्षविषयत्वं चेत्यर्थः। अथ च एतत्त्रयं पृथिवी जलतेजसां साधर्म्यं भवति। इदानीं प्रश्नः अयं समुपस्थितो भवति यत् किं सर्वेषामपि पृथिव्यप्तेजसां रूपवत्वं द्रवत्ववत्वं प्रत्यक्षविषयत्वं भवति। यतोहि तत्र सन्ति कानिचित् स्थलानि, सन्ति केचन प्रभेदाः पृथिव्याः, जलस्य, पुनश्च तेजसः, येषां प्रत्यक्षं न भवति। यत्र रूपं नोपलभ्यते, यत्र द्रवत्वं नोपलभ्यते, तर्हि कथं तावद् एतत् सर्वेषामपि साधर्म्यं भविष्यति एतेषां? तदेव प्रश्नमुखेन पृच्छ्यते। न च चक्षुरादीनां भरजनकपालस्थवह्नेरुष्मणश्च रूपवत्वे किं मानमिति वाच्यम्। तर्हि प्रथमं तावद् रूपवत्वं साधर्म्यं प्रोक्तमस्ति, तद्विषये प्रोच्यते। प्रथमः प्रश्नः भवति चक्षुरादीनां रूपवत्वे किं मानम्? चक्षुरादीनां नाम अथ च चक्षुरिन्द्रियस्य, घ्राणेन्द्रियस्य, रसनेन्द्रियस्य च। यतोहि एतद् अवगन्तव्यम् अस्माकं चक्षुः यदुच्यते तच्चक्षुः वस्तुतः चक्षुरिन्द्रियं न भवति।
अस्माकम् अक्षिणी चक्षुरिन्द्रियं न भवतः, यतोहि अस्माकम् अक्ष्णोः चक्षुरिन्द्रियं विद्यमानं भवति। तत् चक्षुरिन्द्रियम् अक्षिभ्यां भिन्नं भवति। अक्ष्णोरेव विद्यमानं सत् तत् चक्षुरिन्द्रियम् अक्षिभ्यां भिन्नं भवति इति अवगन्तव्यम्। तर्हि यदि चक्षुरिन्द्रियमपि रूपवत् स्यात् तर्हि रूपवतः चक्षुरिन्द्रियस्य प्रत्यक्षं भवेत्, परन्तु रूपवतः चक्षुरिन्द्रियस्य प्रत्यक्षं न जायते। इदम् अक्षिगोलकं प्रत्यक्षविषयं भवति। अक्षिगोलकं यद् भवति तत्तु चक्षुरिन्द्रियं न भवति, अपि तु अक्षिगोलके चक्षुरिन्द्रियं विद्यमानमस्ति। तर्हि चक्षुरिन्द्रिये रूपवत्वमस्ति इत्यत्र किं प्रमाणम्? तथैव अत्र वस्तुतः चक्षुरादीनाम् इति आदिपदमस्ति। आदिपदस्य अयम् अभिप्रायः भवति यत् चक्षुरिन्द्रियस्य, रसनेन्द्रियस्य, घ्राणेन्द्रियस्य च रूपवत्वे किं प्रमाणम्? यतोहि घ्राणेन्द्रियमपि अस्माकं नासिका न भवति। अत एव नैयायिकाः वदन्ति घ्राणेन्द्रियं नासिकाग्रवर्ति। नासिकाग्रे विद्यमानमस्ति घ्राणेन्द्रियं। तत्र नासिकायाम् इन्द्रियं विद्यमानमस्ति, नासिका इन्द्रियं न भवति। तथैव रसनेन्द्रियमपि अस्माकं जिह्वा रसनेन्द्रियं न भवति, अपि तु जिह्वायां रसनेन्द्रियं विद्यमानं भवति। तर्हि तस्य रसनेन्द्रियस्य जिह्वायां विद्यमानस्य, घ्राणेन्द्रियस्य नासिकायां विद्यमानस्य, चक्षुरिन्द्रियस्य अक्ष्णोः विद्यमानस्य रूपवत्वे किं प्रमाणं? न किमपि प्रमाणम् उपलभामहे। तथैव भर्जनकपालस्थो यो वह्निः। भर्जनकपालस्थो वह्निर्नाम यथा भर्जनकपालः भवति, यत्र तण्डुलादीनां भर्जनं क्रियते, भर्जनानन्तरं तत् भुक्तं भवति। तर्हि भर्जनकपालस्थो यो वह्निः, भर्जनकपाले वह्निः अस्ति। वह्निर्यदि भर्जनकपाले न स्यात् तर्हि भर्जनकपाले स्थितस्य अन्नस्य परिपाको न भवेत्, भर्जनं न भवेत्। यद् भर्जनं भवति तत्तु वह्नेरेव कार्यमस्ति, वह्निजन्यं भवति। तर्हि भर्जनकपालस्थो यो वह्निः, तस्य वह्नेः रूपवत्वे किं प्रमाणम् इति प्रश्नः। यतोहि भर्जनकपालस्थो वह्निस्तु चक्षुषा दृश्यमान एव न भवति। चक्षुषा भर्जनकपालस्थो वह्निः नैव दृश्यते। तत्र वह्निः अस्ति इति फलबलेन अनुमीयते। फलबलेन नाम तत्र यदि अन्नादिकं क्षिप्यते तेन अन्नादिषु पाकः भवति। पाकवशात् इदमनुमीयते यत् तत्र वह्निरस्ति। यदि तत्र हस्तस्य स्पर्शः संजायेत तर्हि हस्ते दाहो जायते। सोऽयं दाहः वह्निजन्यः। वह्निजन्योऽयं दाहः अनेन किम् आयातम्? अनेन इदम् आयाति यद् भर्जनकपालस्थो यो वह्निः स वह्निः प्रत्यक्षविषये एव न भवति। तस्मिन् प्रत्यक्षविषये वह्नौ रूपमस्ति इति कथम् अवगन्तव्यम्? तस्य रूपस्य प्रत्यक्षं न भवितुमर्हति। तर्हि प्रत्यक्षं नास्ति चेत् तर्हि तस्य भर्जनकपालस्थवह्नेः तथैव ऊष्मायाम्, ऊष्मणः, ऊष्मणि अपि रूपमस्ति इत्यत्र किं प्रमाणम्? ऊष्मा या भवति तस्यामपि रूपमस्ति इत्यत्र किमपि प्रमाणं नैव लभ्यते। तदेव प्रश्नमुखेन अत्र प्रोक्तं। न च चक्षुरादीनां भर्जनकपालस्थवह्नेरूष्मणश्च रूपवत्वे किं मानमिति वाच्यं तत्र समाधीयते। तत्रापि तेजस्त्वादिना रूपानुमानात्, तत्रापि तेजस्त्वादिना रूपानुमानं भवति।
तेजस्त्वादिन आदिपदमपि अत्र प्रदत्तमस्ति। अस्य अयम् अभिप्रायः भर्जनकपालस्थो वह्निः रूपवान् तेजस्त्वात्। अनेन प्रकारेण तत्र उदाहरणं भवति चाक्षुषवह्निवत्। यथा चाक्षुषः वह्निः तारणवह्निः तृणजन्यो वह्निः रूपवान् अस्ति, तत्र सन्देहः नास्ति। तथैव अत्रापि रूपवत्वम् अनुमातव्यम्। हेतुः भवति तेजस्त्वं। पुनश्च तथा च तत्र तथैव रीत्या चक्षुरिन्द्रियमपि रूपवत् तेजस्त्वात् इति अनुमानम्। वायवानीत तेजोभागः अपि रूपवान् तेजस्त्वादिति अनुमानम्। भर्जनकपालस्थो वह्निः रूपवान् तेजस्त्वादिति अनुमानम्। तथैव ऊष्मा रूपवान् तेजस्त्वादिति अनुमानम्। अनया रीत्या तत्र रूपवत्वम् अनुमीयते। तथैव अत्र आदिपदेन पृथिवीत्व जलत्वयोरपि संग्रहः। तथा च वायवानीतः यः पार्थिवभागः तस्य रूपवत् अनुमातुं शक्यते। तथा हि वायवानीत पार्थिवभागः रूपवान् पृथिवीत्वात्। तथैव घ्राणेन्द्रियं रूपवत् पृथिवीत्वात्। अनयैव रीत्या रसनेन्द्रियस्यापि रूपवत्वम् अनुमातुं शक्यम्। रसनेन्द्रियं रूपवत् जलत्वात् पीतजलवत्। अनया रीत्या तत्रापि अनुमानप्रयोगः कर्तुं शक्यः। तथैव वायवानीतः जलभागः रूपवान् जलत्वात् अत्रापि अनुमानं कर्तुं शक्यम्। अनया रीत्या सर्वत्रापि एतत्सर्वेषु स्थलेषु रूपवत्वं शक्यम् अनुमातुं। तत्रापि तेजस्त्वादिना रूपानुमानादिति प्रोक्तम्। एवं तदेव उच्यते अग्रेपि ग्रन्थकृता स्वयं। एवं वायवानीत पृथिवी जलतेजो भागानामपि पृथिवीत्वादिना रूपानुमानं बोध्यम्। एतत्तु मया प्रतिपादितमेव। इदानीं तावत् प्रश्नान्तरम् उपस्थाप्यते ग्रन्थकृता। न च घटादौ तथा हि द्वितीयं साधर्म्यं प्रोक्तमस्ति। अत्र साधर्म्यत्रयं प्रतिपादितं। रूपद्रवत्वप्रत्यक्षयोगिनः प्रथमास्त्रयः इति वदता विश्वनाथपञ्चाननेन साधर्म्यत्रयं प्रतिपादितं। प्रथमं साधर्म्यं रूपं, द्वितीयं साधर्म्यं द्रवत्वं। तर्हि द्रवत्वमपि साधर्म्यं भवति। तर्हि पश्यतु, घटादौ द्रवत्वम् अस्ति वा? घटादौ तु द्रवत्वं नास्ति। भवता तु किं प्रोक्तं? पृथिवी जलतेजसां साधर्म्यं द्रवत्वमस्ति। परन्तु सर्वेषां पार्थिवानां द्रव्याणां द्रवत्वं न भवति। महता कृतेपि प्रयासे घटादौ द्रव्ये द्रवत्वं नैव दृश्यते। पुनश्च तेजस्यपि सर्वत्र द्रवत्वं न दृश्यते। तथा च तेजस्यपि कुत्रचिदेव सुवर्णादौ द्रवत्वं दृश्यते, परन्तु वह्न्यादौ तु द्रवत्वं नास्ति। तथा च तत्रापि द्रवत्वत्वं सर्वत्र न गच्छति। इति रीत्या द्रवत्वत्वम् अव्याप्तं। तदेव न च घटादौ द्रवत्वत्वम् अव्याप्तं। भवता प्रोक्तमस्ति पृथिवी जलतेजसां साधर्म्यं द्रवत्वमस्ति। तर्हि पृथिवी जलतेजसां सर्वेषामपि द्रवत्वम् आवश्यकं, परन्तु नैवमस्ति। पुनश्च द्रुतसुवर्णादिभिन्ने तेजस्यपि द्रवत्वं नास्ति। तर्हि तत्रापि अव्याप्तम्। इति एतत् साधर्म्यं कथं भवितुमर्हति पृथिवी जलतेजसाम् इति प्रश्नः समुपस्थितो भवति। तदेव प्रश्नं समाधातुम् अग्रे वदति। न च घटादौ द्रुतसवर्णादिभिन्ने तेजसि च द्रवत्वत्वम् अव्याप्तमिति वाच्यं। यदा कदाचित् वाच्यमिति आयाति तत्र पश्यतु, न च इति आरम्भे यदि वाक्यं प्रारब्धमस्ति तर्हि न च इति वाच्यम् इत्यस्य प्राग् अन्वेतव्यं, प्राग् योजयित्वा तदवगन्तव्यं। तथा च इदं वाक्यम् अनया रीत्या अवगन्तव्यं। घटादौ द्रुतसुवर्णादिभिन्ने तेजसि च द्रवत्वत्वम् अव्याप्तमिति न च वाच्यम्।
एवं नैव वक्तुं शक्यं यत् घटादौ द्रुतसवर्णादिभिन्ने तेजसि द्रवत्वत्वम् अव्याप्तमस्ति। कुतः? तत्र किं कारणम्? अग्रे तत्कारणम् उच्यते। वाच्यम् इत्यस्य अनन्तरं यद् वाक्यमायाति तेन वाक्येन कारणमेव प्रतिपाद्यते सर्वत्रापि। एषैव सर्वत्रापि ग्रन्थकृतां शैली भवति। तथा च द्रवत्ववद्वृत्ति द्रव्यत्वव्याप्यजातिमत्वस्य विवक्षितत्वात्। तथा च यदा प्रोक्तमस्ति यत् पृथिवीजलतेजसां साधर्म्यं द्रवत्वमस्ति तदा तस्य अयम् अभिप्रायः नास्ति यत् पृथिवीजलतेजसां साधर्म्यं द्रवत्वमस्ति, किन्तु तस्य अभिप्रायः अत्र विद्यते, अयमस्ति। तथा च द्रवत्ववद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वमेव द्रवत्वमत्र। किं नाम द्रवत्वं? द्रवत्ववद्वृत्तिद्रव्यत्वव्याप्य जातिमत्वम्। तथा च द्रवत्ववद्वृत्ति द्रव्यत्वव्याप्याया जातिः तादृशजातिमत्वमेव अत्र द्रवत्वपदेन साधर्म्यरूपेण विवक्षितम्। अर्थात् पृथिवीजलतेजसां साधर्म्यम् इदमेव भवति यद् द्रवत्ववद्वृत्ति द्रवत्ववति वर्तमाना या द्रव्यत्वव्याप्या जातिः तादृशजातिमत्वं। तथा च पश्यतु, द्रवत्वं कुत्र विद्यते? कुत्रचित् पृथिवी जल तेजस्सु द्रवत्वमस्ति। पृथिव्यां घृतादौ द्रवत्वमस्ति, जले सर्वत्र द्रवत्वमस्ति, तेजसि कुत्रचित् सुवर्णादौ द्रवत्वमस्ति, द्रुतसुवर्णादौ। तर्हि द्रवत्ववत् भवति एतत्त्रयम्, घृतादिकं, जलं, पुनश्च द्रुतसुवर्णादि। तत्र विद्यमाना द्रव्यत्वव्याप्याः जातयः भवन्ति क्रमशः पृथिवीत्वं, जलत्वं, तेजस्त्वं च। तर्हि द्रवत्ववद्वृत्तिद्रव्यत्वव्याप्याः जातयः एतास्तिस्रो जातयः भवन्ति। तर्हि तादृशजातिमत्वम् एतेषु त्रिष्वपि विद्यते। तादृशी जातिः पृथिवीत्वजातिः सर्वस्यामपि पृथिव्यां विद्यते, जलत्वजातिः सर्वस्मिन्नपि जले विद्यते, तेजस्त्वजातिः सर्वस्मिन्नपि तेजसि विद्यते इति सर्वत्रापि लक्षणसमन्वयः भवति। द्रवत्ववद्वृत्ति द्रवत्वद्रव्यत्वव्याप्य जातिमत्वस्य विवक्षितत्वात्। तदेव स्वयं व्याख्याति ग्रन्थकारः। घृतजतु प्रभृतिषु पृथिवीषु जलेषु द्रुतसुवर्णादौ तेजसि च द्रवत्वसत्वात् तत्र च पृथिवीत्वादिसत्वात् तदादाय सर्वत्र लक्षणसमन्वयः। यथा मया प्रतिपादितं तथैव ग्रन्थकारः वदति। घृतजतु प्रभृतिषु, तो जतु अपि किमपि पार्थिवं द्रव्यं भवति, लाक्षा इति उच्यते। तर्हि घृतजतु प्रभृतिषु पृथिव्यादौ द्रवत्वमस्ति, तथैव जलेषु सर्वत्रापि द्रवत्वमस्ति, द्रुतसुवर्णादौ तेजसि द्रवत्वमस्ति। तत्र च क्रमशः पृथिवीत्व जलत्व तेजस्त्वानां विद्यमानत्वात् तेषां पृथिवीत्व जलत्व तेजस्त्वानां क्रमशः पृथिव्यां सर्वत्र जले सर्वत्र तेजसि सर्वत्र विद्यमानत्वात् सर्वेषाम् एतेषां त्रयाणां साधर्म्यं निर्वहति। तदेव अत्र प्रतिपादितम्। इदानीं तावत् तृतीयं यत् साधर्म्यम् उक्तमासीत्, यतोहि कारिकायां साधर्म्यत्रयं प्रतिपादितं। प्रथमं साधर्म्यम् आसीत् रूपवत्वं, द्वितीयं साधर्म्यम् आसीत् द्रवत्ववत्वं, तृतीयं साधर्म्यं किं भवति? प्रत्यक्षयोगित्वं। तर्हि किं नाम प्रत्यक्षयोगित्वं? प्रत्यक्षयोगित्वं नाम प्रत्यक्षविषयत्वं। तर्हि प्रत्यक्षविषयत्वं साधर्म्यं भवति। इदानीं ग्रन्थकारः पृच्छति समाधानाय, यतोहि अग्रे तस्य समाधानमपि दातुं सः इच्छति। तत्र प्रश्नः अयं समुपस्थाप्यते यत् परमाणुवादौ प्रत्यक्षविषयत्वम् अव्याप्तं, प्रत्यक्षविषयत्वं परमाणुवादौ नास्ति। परमाणुरपि पार्थिवपरमाणुः, जलीयः परमाणुः, तेजः परमाणुः, एते त्रयः परमाणवः
पृथिव्यः तेजो भागाः भवन्ति क्रमशः। तत्र च प्रत्यक्षविषयत्वं नास्ति। वयं जानीमः यत् त्रसरेणुपर्यन्तानामेव प्रत्यक्षं भवति, द्वैणुकस्य प्रत्यक्षं न भवति, परमाणोश्च प्रत्यक्षं न भवति। तर्हि प्रत्यक्षविषयत्वं पार्थिवपरमाणु द्वैणुके च, तेजः परमाणु द्वैणुके च, जलीयपरमाणु द्वैणुके च नास्ति। तथा च तत्र इदं प्रत्यक्षयोगित्वं प्रत्यक्षविषयत्वं यत् पृथिवीजलतेजसां साधर्म्यं प्रोक्तं तत्तु सर्वेषु पृथिवीजलतेजसु विद्यमानं नास्ति। तत्र अव्याप्तिः सैवेयम् अव्याप्तिः अत्र समुपस्थापिता। प्रत्यक्षविषयत्वं परमाणुवादौ अव्याप्तम्, एका आपत्तिः। न केवलम् अव्याप्तिरेव, अतिव्याप्तिरपि विद्यते। कथम अतिव्याप्तिरपि विद्यते? यतोहि प्रत्यक्षविषयत्वं केवलं द्रव्यस्यैव न भवति, गुणस्यापि प्रत्यक्षविषयत्वं भवति, रूपमपि प्रत्यक्षं भवति। चक्षुषा रूपं प्रत्यक्षीक्रियते, स्पर्शोऽपि प्रत्यक्षीक्रियते, संख्यापि प्रत्यक्षीक्रियते। अत एव तत्र आदिपदोपादानमस्ति। तथा च प्रोक्तम् अतिव्याप्तं च रूपादाविति। तर्हि इदं प्रत्यक्षविषयत्वं परमाणुवादौ अव्याप्तमस्ति, रूपादौ च अतिव्याप्तमस्ति इति आशंका समुपस्थापिता। इति न च वाच्यम्। अग्रे अग्रिमवाक्येन तस्य प्रश्नस्य समाधानं प्रोच्यते। यतोहि अयम् अभिप्रायः प्रत्यक्षविषयत्वं सामान्यतया प्रत्यक्षविषयत्वरूपं नैव ग्राह्यं। किं तर्हि चाक्षुषलौकिक प्रत्यक्ष विषय वृत्ति द्रव्यत्व व्याप्य जातिमत्वम् अभिप्रेतमस्ति। यदा अत्र प्रोक्तं प्रत्यक्ष विषयत्वं साधर्म्यं पृथिवी जल तेजसां, तर्हि अस्य कथनस्य अभिप्रायः भवति यत् चाक्षुषलौकिक प्रत्यक्ष विषय वृत्ति द्रव्यत्व व्याप्य जातिमत्वम् तथा च चाक्षुषलौकिक प्रत्यक्ष विषय वृत्ति द्रव्यत्व व्याप्य जातिमत्वम् एतेषु त्रिष्वपि विद्यते, नान्यत्र कुत्रचित् विद्यते। एतेषु त्रिषु कुत्रचित् नास्ति एतदपि न, अपितु एतेषु त्रिषु सर्वत्रापि चाक्षुषलौकिक प्रत्यक्ष विषय वृत्ति द्रव्यत्व व्याप्य जातिमत्वमस्ति। पश्यतु कथमेवं भवति। चाक्षुषलौकिक प्रत्यक्ष विषयः घटादिः। चक्षुषा लौकिक प्रत्यक्षं भवति घटस्य, तर्हि चाक्षुषलौकिक प्रत्यक्ष विषयः भवति घटादिः। तत्र घटादौ तथैव चाक्षुषलौकिक प्रत्यक्ष विषयं भवति जलमपि। तडागादौ विद्यमानं जलं यत् पीयते प्रत्यक्षविषयीक्रियते, तथैव चाक्षुषलौकिक प्रत्यक्ष विषयं भवति वह्न्यादिकमपि। तत्र क्रमशः विद्यमानाः द्रव्यत्व व्याप्य जातयः भवन्ति पृथिवीत्वं जलत्वं तेजस्त्वं च। तर्हि पृथिवीत्व जलस्त्व तेजस्त्वत्वमादाय लक्षणसमन्वयः। तर्हि सर्वत्र पृथिव्यां पृथिवीत्ववत्तं विद्यते, सर्वत्र जले जलत्वमस्ति, सर्वत्र तेजसि तेजस्त्वमस्ति इति लक्षणसमन्वयः। तदेवाह चाक्षुषलौकिक प्रत्यक्ष विषय वृत्ति द्रव्यत्व व्याप्य जातिमत्वस्य विवक्षितत्वात्। इदानीं तावत् प्रश्नः समुपस्थाप्यते, भो चाक्षुषपदं किमर्थं दीयते भवद्भिः? केवलं लौकिक प्रत्यक्ष विषय वृत्ति द्रव्यत्व व्याप्य जातिमत्वं कुतः न उच्यते? तत्र कारणमिदं यत् चाक्षुषपदोपदानुपादाने इदं लक्षणम् इदं साधर्म्यम् अतिव्याप्तं भवेत्, आत्मनि अतिव्याप्तं भवेत्। आत्मा तावत् मानस प्रत्यक्ष विषयो भवति, मनसा आत्मनः प्रत्यक्षीकरणं भवति। तथा च अग्रे प्रोच्यते यत् अध्यक्षो विशेषगुणयोगतः, विशेषगुणयोगदाने विशेषगुणयोगतः विशेषगुणयोगे सति, अर्थात ज्ञानादीच्छादि सद्भावे आत्मनः प्रत्यक्षं जायते। यदि आत्मनि ज्ञानमस्ति, यदि आत्मनि इच्छा अस्ति, तर्हि आत्मनः इच्छाया विशिष्टस्य ज्ञान विशिष्टस्य च प्रत्यक्षं भवति।
तर्हि आत्मनः प्रत्यक्षं यद्यपि भवति परन्तु आत्मनः मनसा प्रत्यक्षं भवति न चक्षुषा। तर्हि चाक्षुषलौकिकप्रत्यक्षविषयत्वं तस्य नास्ति। तदेवाह चाक्षुषलौकिकप्रत्यक्षविषयवृत्ति द्रव्यत्वव्याप्यजातिमत्वस्य विवक्षितत्वात्। तर्हि चाक्षुषलौकिकप्रत्यक्षविषयवृत्ति द्रव्यत्वव्याप्या जातिः तादृशजातिमत्वम् अत्र विवक्षितम्। अनया रीत्या आत्मनि अतिव्याप्तिर्न भवति। चाक्षुषपदानुपादाने तु आत्मन्यपि अतिव्याप्तिर्भवेत्। यतोहि यदि तत्र एतन्नोच्यते तदा आत्मनिपि अतिव्याप्तिः स्यात्। अतएव आत्मनि अतिव्याप्तिर्मा भूत् इति धिया अत्र चाक्षुषपदोपादानं कृतम्। आत्मनि अतिव्याप्तिवारणाय चाक्षुषेति गुरुणी इति अग्रे प्रोच्यते। गुरुणी गुरुणी द्वे रसवती द्वयोर्नैमित्तिको द्रवः। तर्हि अत्र गुरुणी द्वे रसवती द्वयोर्नैमित्तिको द्रवः इति कथनेन द्वयोः साधर्म्यं प्रथमं प्रतिपाद्यते। पृथिवी जलयोः। पृथिवी जलयोः किं साधर्म्यं भवति? गुरुत्ववत्वं तथा च रसवत्वम्। अग्रे द्वयोर्नैमित्तिको द्रवः इति कथनेन पृथिवी तेजसोः साधर्म्यं भवति नैमित्तिकद्रवत्वत्वम् इति प्रोच्यते। तथा च गुरुणी द्वे रसवती द्वयोर्नैमित्तिको द्रवः इति कथनेन अनयोः साधर्म्यम् अत्र प्रतिपादितम्। तथा च गुरुत्ववत्वं रसवत्वं च पृथिवी जलयोः इति अभिप्रायः इत्यर्थः। अर्थात् पृथिवी जलयोः साधर्म्यं भवति गुरुत्वत्वं रसवत्वं च। इदानीं पूर्वं यथा आपत्तिः प्रतिपादिता आसीत् तादृशी एव आपत्तिः अत्रापि प्रश्नमुखेन उपस्थाप्यते। केयम् आपत्तिः? सा आपत्तिरेषा आसीत् यत् घ्राणेन्द्रियादीनां गुरुत्ववत्वम् अस्ति इत्यत्र किं प्रमाणम्? तथैव वायवानीतः यः पार्थिवभागः तत्र गुरुत्ववत्वम् अस्ति इत्यत्र किं प्रमाणम्? तर्हि वायवानीतपार्थिवभागे गुरुत्ववत्वसत्त्वे किं प्रमाणम्? तथैव घ्राणेन्द्रियादीनां गुरुत्वत्वे किं प्रमाणम्? तदेव प्रश्नमुखेन समुपस्थाप्यते, समाधानं च दीयते। न च घ्राणेन्द्रियादीनां, घ्राणेन्द्रियादीनां नाम घ्राणेन्द्रियस्य पुनश्च रसनेन्द्रियस्य गुरुत्ववत्वे किं प्रमाणम्? तथैव रसादिमत्वेपि किं प्रमाणम्? न च घ्राणेन्द्रियादीनां तथैव वायवानीतपार्थिवादिभागानां रसादिमत्वे किं प्रमाणम् इति वाच्यं। यतोहि वायवानीतपार्थिवभागस्य रसनेन्द्रियेण प्रत्यक्षं तु न भवति। तर्हि तत्र रसवत्वे किं प्रमाणमस्ति? किमपि प्रमाणं नास्ति इति प्रतीयते। तदाह तत्रापि पृथिवीत्वादिना तदनुमानात्, अर्थात् तत्रापि घ्राणेन्द्रियादिषु वायवानीतपार्थिवादिभागेषु च तत्रापि रसादिमत्वं गुरुत्ववत्वम् अनुमीयते पृथिवीत्वादिना हेतुना। अर्थात् पृथिवीत्वं हेतुविधिया समुपस्थाप्य तथैव जलत्वं हेतुविधिया गृहीत्वा अनयोः घ्राणेन्द्रियस्य रसनेन्द्रियस्य च रसवत्वम् अनुमीयते, गुरुत्ववत्वम् अनुमीयते। तथा च भवति अयम् अनुमानाकारः। घ्राणेन्द्रियं गुरुत्ववत्, घ्राणेन्द्रियं रसवत्, पृथिवीत्वात् घटादिवत्। तथैव रसनेन्द्रियं गुरुत्ववत्, रसनेन्द्रियं रसवत्, जलत्वात् जलादिवत् इति रीत्या तत्रापि रसवत्वानुमानं भवति, गुरुत्वानुमानं च भवति। तदेवत्र प्रोक्तं। न च घ्राणेन्द्रियादीनां वायवानीतपार्थिवादिभागानां च रसादिमत्वे किं मानमिति वाच्यं। तत्रापि पृथिवीत्वादिना तदनुमानात्। अग्रे च पुनः प्रोक्तमस्ति द्वयोः नैमित्तिकद्रवत्वत्वम्।
द्वयोर्नाम पृथिवी तेजसोः। तर्हि पृथिवी तेजसोः कथं नैमित्तिकद्रवत्वत्वमस्ति इति सर्वत्रापि तु पृथिवी तेजसोः द्रवत्वत्वं नैव प्रतीयते। तत्र द्रवत्वं सर्वत्र नास्ति इति अव्याप्तं भविष्यति। यथा प्रथमम् अपि एषः प्रश्नः समुपस्थापितः आसीत् तथैव तदुच्यते। न च नैमित्तिकद्रवत्वं घटादौ वह्न्यादौ च अव्याप्तमिति वाच्यं। यतोहि वह्निना अत्यन्तसंयोगे कृते सत्यपि घटादौ द्रवत्वं न जायते, तथैव वह्न्यादावपि द्रवत्वं न जायते। तर्हि कथं द्रवत्वं भवेत् पृथिवी तेजसोः? अत्र तु भवता प्रोक्तं द्वयोर्नैमित्तिको द्रवः, परन्तु पृथिवी तेजसोः सर्वत्रापि द्रवत्वं नैमित्तिकद्रवत्वत्वं न भवति इति अव्याप्तं भवति इति वाच्यं न च वाच्यं। कुतः? यतोहि नैमित्तिकद्रवत्वत्वम् इति यत् प्रोक्तमस्ति तस्य अभिप्रायः भिन्नः भवति। कोऽयम् अभिप्रायः तस्य उच्यते? नैमित्तिकद्रवत्वत्वं नाम नैमित्तिकद्रवत्वसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं। तदेव उक्तं नैमित्तिकद्रवत्वसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वस्य विवक्षितत्वात्। अर्थात् द्वयोर्नैमित्तिको द्रवः इति कथनेन नैमित्तिकद्रवत्वसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं विवक्षितं भवति। तथा च यदि अनया रीत्या प्रोच्यते चेत् तर्हि काचिदपि समस्या नास्ति। यतोहि नैमित्तिकद्रवत्वाधिकरणे विद्यमाना द्रव्यत्वव्याप्या जातिः। का जातिः? पृथिवीत्वजातिः, तेजस्त्वजातिश्च। यतोहि पृथिव्यां किञ्चित् घृतादिकं घृतुजतु प्रभृतिषु द्रवत्वं विद्यते। घृतुजतु प्रभृति पृथिवीत्वस्य द्रवत्वस्य अधिकरणं भवति। तर्हि द्रवत्वसमानाधिकरणं द्रवत्वाधिकरणे विद्यमानम् अस्ति पृथिवीत्वं। तथैव द्रवत्वाधिकरणं तेजः भवति धृतसुवर्णादिकं, तत्रापि विद्यमानमस्ति तेजस्त्वं। तर्हि नैमित्तिकद्रवत्वसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं तादृशजातिमत्वमादाय लक्षणसमन्वयः भवति सर्वत्र। तदेव प्रोक्तं नैमित्तिकद्रवत्वसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वस्य विवक्षितत्वम्। तर्हि अनया रीत्या सर्वत्रापि नैमित्तिकद्रवत्वसमानाधिकरणद्रव्यत्वव्याप्यजातिमत्वं सर्वस्मिन्नपि तेजसि सर्वस्यामपि पृथिव्यां विद्यमानमस्ति। अस्माद्धेतोः पृथिवी तेजसोः इदं साधर्म्यं निर्वहति। तत्र काचिदपि समस्या न भवति, अव्याप्त्यादिदोषो न भवति। तदेव अत्र प्रोक्तम्। अग्रे प्रोच्यते आत्मानो भूतवर्गाश्च विशेषगुणयोगिनः। आत्मानः भूतवर्गाश्च। भूतवर्गस्य नाम पृथिवी जल तेजो वायवाकाशानां भूतवर्गता। यतोहि एतेषां भूतपदवाच्यता भवति। भूतत्वम् एतेषां पञ्चानां भवति। तदेव उच्यते आत्मानः भूतवर्गाश्च। अर्थात् पृथिवी जल तेजो वायवाकाशात्मनाम् एतेषां षण्णां किं साधर्म्यं भवति? विशेषगुणयोगिनः एते भवन्ति। अर्थात् एतेषां साधर्म्यं भवति विशेषगुणयोगित्वं, विशेषगुणवत्वं साधर्म्यं भवति। तदेव आत्मानो भूतवर्गाश्च विशेषगुणयोगिनः। अनया रीत्या आत्मनः भूतवर्गस्य च साधर्म्यं विशेषगुणवत्वं प्रतिपादितं भवति। तदेवाह व्याख्यायां न्यायसिद्धान्तमुक्तावल्यां पृथिव्य आत्मान इति पृथिव्यतेजो वायवाकाशात्मनां विशेषगुणवत्वम् इत्यर्थः। अर्थात् पृथिवी जल तेजो वायु आकाशात्मनाम् एतेषां षण्णां विशेषगुणवत्वं साधर्म्यम्। अनया रीत्या साधर्म्य निरूपण प्रकरणम् अत्र समाप्तिमेति। अतएव वैधर्म्य निरूपणम् अपि ततः प्रारभते। ततः वदति यदुक्तं यस्य साधर्म्यं वैधर्म्यम् इतरस्य तत्। यत् यस्य साधर्म्यं प्रोक्तं
तदेव साधर्म्यम इतरस्य वैधर्म्यम भवति। तथा च सर्वत्रापि एतद् अवगन्तुं शक्यते। कुत्रचित् विहाय, कुत्र विहाय, केषां परित्यागः करणीयः, तत्र स्वयमेव व्याख्यायां वदति ग्रन्थकारः, गेयत्वादिकं विहाय इति बोध्यम्। अर्थात् गेयत्वम्, अभिधेयत्वं, प्रमेयत्वम्, एतत् सर्वाच्यत्वम्, एतत् सर्वं वस्तुतः कस्यचिदपि वैधर्म्यं न भवति। एतानि तावत् सर्वेषामपि साधर्म्यभूतानि। अतएव एतानि विहाय, गेयत्वम्, अभिधेयत्वं, प्रमेयत्वं, वाच्यत्वम्, एतानि विहाय किञ्चिदन्यदपि भवितुमर्हति तादृक् भेदप्रतियोगित्वादिकं, तर्हि तत्सर्वं विहाय। अतएव आदिपदेन अत्र प्रोच्यते परिगणनं नैव कृतमस्ति, सन्धि तादृक् कानिचन तत्त्वानि येषां कस्यचिदपि वैधर्म्यता न भवति, सर्वेषामपि तत्साधर्म्यमेव भवति। तदेवाह ज्ञायत्वादिकं विहाय इति बोध्यम्। तत्तु न कस्यापि वैधर्म्यं केवलान्वयित्वात्। तत्तु कस्यचिदपि वैधर्म्यं न भवति। कुतो कस्यचिदपि वैधर्म्यं न भवति? यतोहि तत् केवलान्वयी अस्ति। केवलम् अन्वय एव यस्य विद्यते स भवति केवलान्वयी। यस्य केवलम् अन्वय एव लभ्यते, कुत्रचिदपि व्यतिरेको न लभ्यते, स भवति केवलान्वयी। अतएव अत्र प्राह एतानि विहाय अन्यत् सर्वं यदस्ति तत् यस्य साधर्म्यरूपेण प्रतिपादितं तद्विहाय अन्येषां वैधर्म्यं भवति। यथा पश्यतु अत्रैव इदानीमेव प्रोक्तम् आत्मानो भूतवर्गाश्च विशेषगुणयोगिनः। अयम् अभिप्रायः पृथिव्यप्तेजो वायुवाकाशात्मनां साधर्म्यं भवति विशेषगुणवत्वम्। अर्थात् पृथिव्यप्तेजो वायुवाकाशा भिन्नानां, भिन्नानि यानि द्रव्याणि भवन्ति तेषां, पुनश्च अन्येपि ये पदार्थाः सन्ति, अन्ये ये गुणाः सन्ति, अन्यानि यानि कर्माणि सन्ति, सामान्यानि सन्ति, समवायः, अभावः, सर्वेषामपि इदं वैधर्म्यं भवति। विशेषगुणवत्वं केवलम् एतेषां षण्णां साधर्म्यम्, अन्येषां तु वैधर्म्यं। तथैव यदा प्रोक्तं गुरुणी द्वे रसवती, द्वयोः गुरुत्वत्वं साधर्म्यम्, अयम् अभिप्रायः अन्येषां वैधर्म्यं भवति गुरुत्वत्वं। यदा द्वयोर् साधर्म्यं भवति रसवत्वं, तदा अयम् अभिप्रायः भवति यत् अन्येषां वैधर्म्यं भवति रसवत्वं। तदेव अत्र ग्रन्थकृता प्रोक्तं यदुक्तं यस्य साधर्म्यं वैधर्म्यम् इतरस्य तत्, तत्तु न कस्यापि वैधर्म्यं केवलान्वयित्वात्। इदानीं तावत् केषां द्रव्याणां के गुणाः भवन्ति इति प्रतिपादयितुं ग्रन्थकारः वदति। स्पर्शादयोष्टौ वेगाख्यः संस्कारो मरुतो गुणाः। अर्थात् स्पर्शादयः अष्टौ, स्पर्श, संख्या, परिमाण, पृथक्त्व, संयोग, विभाग, परत्व। तर्हि स्पर्शादयो अष्टौ, स्पर्शादारभ्य अष्टौ, स्पर्शः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वम्, अपरत्वं च। तर्हि एते अष्टौ गुणाः। अथ च वेगाख्यः संस्कारः। एवं तावत् नवगुणाः मरुतः गुणाः भवन्ति। मरुतः नाम वायोः गुणाः भवन्ति। तथा च अग्रे प्रोच्यते स्पर्शाद्यष्टौ रूपवेगौ द्रवत्वं तेजसो गुणाः। तथा च स्पर्शादयोष्टौ, स्पर्शाद्यष्टौ गुणाः ये पूर्वं परिगणिताः, तथैव अत्रापि तत्र रूपवेगौ योजनीयौ, द्रवत्वं च योजनीयं। तथा च अनया रीत्या तेजसः 11 गुणाः भवन्ति। तथा च स्पर्श, संख्या, परिमाण, पृथक्त्व, संयोग, विभाग, परत्वापरत्व, रूपं, वेगः, द्रवत्वं च एते तेजसो गुणाः भवन्ति। 11 गुणाः तेजसः भवन्ति। तथैव स्पर्शादयोष्टौ वेगाश्च द्रवत्वं च गुरुत्वकं, रूपं रसस्तथा स्नेहो वारिणेते 14। तर्हि इदानीं तावत्
वारिणि जले चतुर्दश गुणाः भवन्ति तदुच्यते। के चतुर्दश गुणाः जले भवन्ति? स्पर्शादयोष्टौ पूर्ववदेव वेगः, गुरुत्वं, द्रवत्वं, रूपं, रसः, स्नेहश्च। तर्हि अष्टौ गुणाः ते पुनश्च वेगः इति नवमः, द्रवत्वम् इति दशमो गुणः, गुरुत्वम् इति एकादशो गुणः, रूपम् इति द्वादशो गुणः, रसः इति त्रयोदशो गुणः, स्नेहः चतुर्दश गुणः। अनया रीत्या एते चतुर्दश गुणाः जले भवन्ति। अग्रे तावत् पृथिव्यामपि चतुर्दश गुणाः तिष्ठन्ति इति वदति। के तावत् चतुर्दश गुणाः पृथिव्यां तिष्ठन्ति? तदुच्यते स्नेहहीना गन्धयुताः। अर्थात् पूर्वं ये गुणाः प्रतिपादिताः सन्ति स्पर्शादयोष्टौ वेगश्च, द्रवत्वं, गुरुत्वं, रूपं, रसः, स्नेहः इति जले चतुर्दश गुणाः इति प्रोक्ताः। तत्र स्नेहः त्यक्तव्यः, स्नेहस्थाने गन्धः योजनीयः। तथा च एते चतुर्दश गुणाः पृथिव्यां भवन्ति तदेवाः। स्नेहहीना गन्धयुता क्षुता एतौ एते चतुर्दश। पुनश्च आत्मन्यपि चतुर्दश गुणाः भवन्ति। के चतुर्दश गुणाः आत्मनि भवन्ति? धर्माधर्मो गुणा एते ह्यात्मनस्युश्चतुर्दश। धर्माधर्मो गुणा एते आत्मन बुद्ध्यादिषट्कं संख्यादिपञ्चकं भावना तथा धर्माधर्मो गुणा एते आत्मनस्युश्चतुर्दश। तथा च बुद्ध्यादिषट्कं बुद्धि, सुख, दुख, इच्छा, द्वेष, प्रयत्न इमे षड् भवन्ति गुणाः। पुनश्च संख्यादिपञ्चकं संख्या, परिमाण, पृथक्त्व, संयोग, विभागाः एते पञ्चगुणाः। तर्हि एकादश गुणाः एवं सञ्जाताः। पुनश्च धर्माधर्मौ, पुनश्च भावना, संस्कारात्मिका भावना। अनया रीत्या चतुर्दश गुणाः आत्मनः भवन्ति। अथ च संख्यादिपञ्चकं कालदिशो शब्दश्च ते चखे। संख्यादिपञ्चकं कालदिशोः केवलं पञ्चगुणाः भवन्ति। कथं पञ्चगुणाः भवन्ति? संख्यादिपञ्चकं संख्या, परिमाण, पृथक्त्व, संयोग, विभागाः इमे पञ्चगुणाः काले भवन्ति। एते एव पञ्चगुणाः दिशायामपि भवन्ति। शब्देपि इमे पञ्चगुणाः भवन्ति, परन्तु एकः अतिरिक्तोऽपि गुणः शब्दे आकाशे आकाशे तावत् एते पञ्चगुणाः भवन्ति, परन्तु एकः अतिरिक्तोऽपि गुणः आकाशे भवति, स गुणः भवति शब्दः। तथा च संख्यादिपञ्चकं कालदिशोः शब्दश्च ते च खे नाम आकाशे। तथा च अनया रीत्या आकाशे तावत् षड्गुणाः भवन्ति। पुनः ईश्वरे कति गुणाः भवन्ति इति प्रतिपादयति ग्रन्थकारः। संख्यादिपञ्चकं बुद्धिरिच्छा यत्नोऽपि चैश्वरे। संख्यादिपञ्चकं संख्या, परिमाण, पृथक्त्व, संयोग, विभागाः एते पञ्चगुणाः। पुनश्च बुद्धिः, इच्छा, यत्नः एते गुणाः ईश्वरे भवन्ति, परमेश्वरे भवन्ति। अर्थात् परमेश्वरे अष्टौ गुणाः भवन्ति। तत्र इदम् अवगन्तव्यं यत् बुद्धि, इच्छा, प्रयत्नाः ईश्वरे वर्तमानाः सर्वदा नित्या एव भवन्ति, अनित्याः न भवन्ति। जीवे वर्तमाना इमे तु अनित्याः भवन्ति, परमात्मनि तु नित्याः भवन्ति इति अवगतम्। पुनश्च मनसि के गुणाः भवन्ति? तदुक्तं परापरत्वे संख्याद्याः पञ्चवेगश्च मानसे। परापरत्वे परत्वं च अपरत्वं च एतद्द्वयं। पुनश्च संख्यादयः पञ्च संख्या, परिमाण, पृथक्त्व, संयोग, विभागाः एते पञ्च। पुनश्च परत्वम् अपरत्वम् एतद्द्वयं योजनीयं। तर्हि सप्तगुणाः भवन्ति। पुनश्च एकः गुणः अन्योऽपि वेगः। तर्हि अष्टौ गुणाः मनस्यपि भवन्ति। वेगश्च मानसे, तर्हि मानसे इमे अष्टौ गुणाः भवन्ति। तदेव अत्र प्रोच्यते न्यायसिद्धान्तमुक्तावल्याम्। एतत् अत्यन्तं स्पष्टमस्ति। कारिकायां केवलं परिगणनमत्र कृतमस्ति, तत्र किञ्चित् अधिकं नैव अवगन्तव्यमस्ति इति धिया ग्रन्थकृता केवलम् एकयैव पङ्क्त्या एतत् सर्वमपि प्रतिपादितं।
साधर्म वैधर्मे निरूप्य संप्रति प्रत्येकं पृथिव्यादिकं निरूपयति तत्रेति। अर्थात केवलम इदम अवतार्यैव ग्रंथकृत अयं ग्रंथः पूर्णतां प्राप्तः।